भवतां समेषां ईपीजी पाठशाला परियोजनायां सुस्वागतं व्याहरामि। अहं वैद्यसुब्रह्मण्याभिधेयः राष्ट्रीय संस्कृत संस्थानस्य वेदव्यास परिसरे व्याकरण विभागे अध्यापकः अस्मि। अधुना पाठेऽस्मिन् अहं स्तोष्ठुनाश्चुः ष्ठुनाष्ठुः उदस्थास्तंभोः पूर्वस्य खरिच डस्सी धुट् इत्येतानि पंचसूत्राणि अधिकृत्य प्रतिपादयितुम् इच्छामि। प्रौढमनोरमायां भट्टोजीदीक्षित विरचितायां हल्सन्धि प्रकरणे इमानि पंचसूत्राणि व्याख्यातानि वर्तन्ते। स्तोष्ठुनाश्चुः ष्ठुनाष्ठुः उदस्थास्तंभोः पूर्वस्य खरिच डस्सी धुट् इतीमानि सूत्राणि विधिसूत्राणि भवन्ति। स्तोष्ठुनाश्चुः इति सूत्रेण ष्ठुत्वं विधीयते, ष्ठुनाष्ठुः इति सूत्रेण ष्ठुत्वं विधीयते, उदस्थास्तंभोः पूर्वस्य इति सूत्रेण पूर्वसवर्णः विधीयते, खरिच इति सूत्रेण झलां चरादेशः विधीयते, डस्सी धुट् इति सूत्रेण धुडागमः विधीयते। एतेषां पञ्चानां सूत्राणां विश्लेषणम् इत ऊर्ध्वम् अहं करोमि क्रमशः। आदौ तत्र स्तोष्ठुनाश्चुः इति सूत्रमधिकृत्य पश्यामः। स्तोष्ठुनाश्चुः इति सूत्रं स्तोः श्चुना श्चुः इति त्रिपदात्मकमिदं सूत्रं। नात्र सूत्रे कस्यचित् पदस्य अनुवृत्तिं पश्यामः। स्तोः सुच तुश्च अनयोर्द्वन्द्व समासः कृतः, तस्य षष्ट्येकवचनम् इदं रूपम्। श्चुना इति शिच चुश्च अनयोर्द्वन्द्व समासः, तत्र तृतीयैकवचनं रूपम्। श्चुः चुश्च अनयोर्द्वन्द्व समासः कृतः, तत्र प्रथमैकवचनम् इदं रूपम्। द्वन्द्व समासः द्विविधः। इतरेतरयोगद्वन्द्वः, समाहारद्वन्द्वश्च। समाहारद्वन्द्वे कृते सर्वदा तत्र एकवचनं नपुंसकत्वं च भवति समासस्य। उदाहरणार्थं पाणी च पादौ च अनयोः समाहारः पाणिपादम्, रतश्च गजश्च अश्वश्च रतगजाश्वम्, अहिश्च नकुलश्च अनयोः समाहारः अहिनकुलम् इत्येवं रीत्या यत्र यत्र समाहारद्वन्द्वः भवति तत्र तत्र समासस्य नपुंसकत्वम् एकवचनान्तत्वं च भवति। द्वन्द्वस्य अपरः भेदः भवति इतरेतरयोगः। इतरेतरयोगद्वन्द्वे तु उत्तरपदस्य यद्लिङ्गं तदेव समासस्य लिङ्गं भवति, तथा तत्र द्वयोः पदयोः समासे द्विवचनं, बहूनां चेत् बहुवचनम् इत्येवं ज्ञातव्यम्। रामश्च कृष्णश्च रामकृष्णौ, हरिश्च हरश्च हरिहरौ। अत्र द्वयोः पदयोः समासात् द्विवचनं वयं पश्यामः। रामश्च लक्ष्मणश्च सीता च रामलक्ष्मणसीताः, अत्र बहूनां समासात् बहुवचनम्। उत्तरपदस्य यद्लिङ्गं तदेव वयं लिङ्गम् अत्र भवति समासस्य। यदि उत्तरपदस्य पुंस्त्वं तर्हि समासस्यापि पुल्लिङ्गत्वं, यदि उत्तरपदं स्त्रीलिङ्गे स्यात् तर्हि समासस्यापि स्त्रीलिङ्गत्वं, यदि उत्तरपदं नपुंसके स्यात् तर्हि समासोऽपि नपुंसकलिङ्गे भवति। एवं रीत्या ज्ञातव्यः। तर्हि प्रकृते स्तोः श्चुना श्चुः इति त्रिषु अपि पदेषु द्वन्द्वसमासः कृतः, परन्तु कः द्वन्द्वः? समाहारद्वन्द्वो वा इतरेतरयोगद्वन्द्वो वा? अत्र यस्य कस्यापि द्वन्द्वस्य आश्रयणे कश्चन दोषः वर्तते एतेषु त्रिषु अपि निर्देशेषु। स्तोः सुच तुश्च अनयोः समाहारः इति समाहारद्वन्द्वनिर्देशे सति नपुंसकत्वम् एकवचनं च भाव्यम् अत्र समासे। अत्र एकवचनं च दृश्यते, परन्तु नपुंसकत्वं नास्ति, पुंस्त्वे वर्तते अयं समासः। यथा वा
शंभोः इति वत् तद्वत् स्तोः इति पुंस्त्वनिर्देशः वर्तते। अतः समाहारद्वन्द्वाश्रयने लिंगे दोषः दृश्यते। यदि इतरेतरयोगद्वन्द्वाश्रयने अत्र पुंस्त्वनिर्देशस्तु साधुः परन्तु वचननिर्देशे असाधुत्वं दृश्यते। तत्र एकवचनं निर्दिष्टं, स्त्वोः इति द्विवचनेन निर्देष्टव्यमासीत्। अतः इतरेतरयोगद्वन्द्वाश्रयने वचने दोषः, समाहारद्वन्द्वाश्रयने लिंगे दोषः इति त्रिषु अपि निर्देशेषु इमौ दोषौ वर्तेते। त्रिषु अपि समस्तपदेषु स्तोः, चुना, श्चुः इति त्रिषु अपि द्वन्द्वनिर्देशेषु यस्य कस्यापि द्वन्द्वस्य आश्रयने इतरेतरयोगद्वन्द्वस्य आश्रयने वचनदोषः, समाहारद्वन्द्वाश्रयने लिंगदोषश्च दृश्यते। अतः अत्र साधुत्वं सौत्रत्वात् अस्ति इति वक्तव्यम्। अर्थात् इतरेतरयोगद्वन्द्वाश्रयने एकवचननिर्देशः सौत्रः, सूत्रत्वात् सूत्रप्रयोगत्वात् आर्षप्रयोगत्वात् अस्य साधुत्वम् एकवचननिर्देशस्य इति। अथवा समाहारद्वन्द्वाश्रयने नपुंसकेन वक्तव्ये पुल्लिंगेन उक्तम् इति लिंगनिर्देशस्य साधुत्वं कल्पनीयम्। आहत्य त्रिषु अपि निर्देशेषु वर्तमानः यः कश्चन वा दोषः तस्य सौत्रत्वात् साधुत्वं कल्प्यते। तथा च अत्र निर्देशस्य साधुत्वम् उपपादयितुं। ततः परं सूत्रार्थं पश्यामः, तदुदाहरणं च स्तोः सुच तुश्च अनयोः द्वन्द्वः तस्य स्तोः इत्युक्तम्। सु इत्यनेन सकारः गृह्यते, तु इत्यनेन तवर्गः गृह्यते। एवं च सकार तवर्गयोः इत्यर्थः लब्धः। श्चुना इत्यस्य शकार चवर्गाभ्याम् इत्यर्थः लब्धः। श्चुः नाम शकार चवर्गौ इत्यर्थः। एवं च सकार तवर्गयोः स्थाने शकार चवर्गौ भवतः। कदा? शकार चवर्गेन योगे सति। अत्र निमित्तं सप्तम्यां नास्ति अपितु तृतीयायां वर्तते। अतः योगः संबंधः भवेत् सकारतवर्गयोः, शकारचवर्ग संबंधः भवेत्। स च पूर्वत्र वा भवितुमर्हति, परत्र वा भवितुमर्हति। एवं सति सकारतवर्गयोः शकारचवर्गाभ्यां योगे सति शकारचवर्गौ स्याताम् इत्यर्थः सिद्धः। उदाहरणेन सूत्रार्थस्य समन्वयं कुर्मः। तत् च, अत्र तत् इत्यत्र तकारः अन्तिमः वर्तते, तकारः सः तवर्गे अन्तर्भवति। ततः परत्र चकारः चवर्गीयः वर्णः तद्योगः वर्तते इति कारणात् तत् इत्यत्र तकारस्य श्चुत्वादेशः भवति। तर्हि तकारस्य स्थाने चकारः तच्च इति रूपं सिद्धम्। अत्र सकारतवर्गयोः स्थाने शकारचवर्गौ आदिश्यते। तर्हि सकारस्य स्थाने शकारादेशः, तवर्गस्य स्थाने चवर्गादेशः। तत्रापि तवर्गे पञ्चवर्णाः, चवर्गे पञ्चवर्णाः। तत्र क्रमशः तकारस्य स्थाने चकारः, थकारस्य स्थाने छकारः, दकारस्य स्थाने जकारः, धकारस्य स्थाने झकारः, नकारस्य स्थाने ञकारः इत्येवं सूत्रार्थः बोद्धव्यः। एवं च शकारतवर्गयो शकारचवर्गाभ्यां योगे शकारचवर्गौ स्तः इति। सत् चित्, सत् चित् अत्रापि तकारात् परत्र चकारः वर्तते। एवं च तवर्गीयस्य वर्णस्य चवर्गीयवर्णेन चकारेण योगस्य सत्त्वात् तकारस्य स्थाने चकारादेशे सच्चित् इति रूपं सिद्धम्। हरिस् शेते, हरिस् इत्यत्र सकारः वर्तते, ततः परत्र शकारः वर्तते। अतः सकारस्य स्थाने शकारादेशे हरिष्येते इति रूपम्। हरिस् चिनोति, सकारः वर्तते हरिस् इत्यत्र, ततः परं चिनोति इत्यत्र चवर्गीयवर्णः चकारः वर्तते। अतः सकारस्य शकारादेशे हरिश्चिनोति इत्यपरं रूपम्। शार्ङ्गिं जय, नकारस्य नकारः वर्तते अत्र तवर्गीयः वर्णः, ततः परत्र जकारः जय, हे शार्ङ्गिं जय। तर्हि चवर्गीयवर्णः जकारः तत्र परत्र वर्तते। तन्नकारस्य चुत्वं भवति, चवर्गीयवर्णः नकारस्थाने ञकारादेशे शार्ङ्गिञ्जय इति रूपं सिद्धम्। एवं च अस्य सूत्रस्य नाना उदाहरणानि सन्ति। एवं च तच्च, सच्चित्, हरिष्येते, हरिश्चिनोति, शार्ङ्गिञ्जय इत्यादीनि उदाहरणानि अत्र दृष्टानि। अत्र सूत्रे
उद्देश्य विधेययोरेव यथासंख्यम न तो उद्देश्य निमित्तयोः। अर्थात उद्देश्यम सकार तवर्गौ, विधेयम शकार चवर्गौ, निमित्तम शकार चवर्गौ। सकार तवर्गयो स्थाने शकार चवर्गौ विधीयेते। सकारस्य स्थाने शकारादेशः, तवर्गस्य स्थाने चवर्गादेशः। तत्रापि तवर्गे पंचवर्णाः चवर्गे पंचवर्णाः। तत्र क्रमशः प्रथम तकारस्य चकारः, थकारस्य छकारः, दकारस्य जकारः, धकारस्य झकारः, नकारस्य ञकारः भवति। एवं च उद्देश्य विधेययोः यथासंख्येन प्रवृत्तिरस्ति, उद्देश्य निमित्तयोः यथासंख्यं नास्ति। अर्थात सकारस्य शकारादेशः शकारेण योगेपि भवति, चवर्गेण योगेपि भवति। नात्र उद्देश्य निमित्तयोः यथासंख्यं यदा स्यात् तर्हि सकारस्य शकारादेश शकारेण योगे सत्येव इत्यर्थः स्यात्। तवर्गस्य चवर्गादेशो भवति कदा चवर्गेण योगे सत्येव इत्यर्थः स्यात् यदि उद्देश्य निमित्तयोरपि यथासंख्यं स्यात्। परन्तु उद्देश्य निमित्तयोः अत्र यथासंख्यं न। सकार तवर्गयोः शकार चवर्गाभ्यां शकारे परे वा अथवा चवर्ग घटितैः वर्णैः येन केनापि सह संबन्धे सति तदानीमपि सकार तवर्गयोः स्थाने शकार चवर्गौ भवेताम्। तत्र उद्देश्य विधेययोरेव यथासंख्यं न तु उद्देश्य निमित्तयोः। अतएव हरिश्चिनोति इत्यत्र सकारस्य चकारे परेपि शकारादेशः क्रियते। अन्यथा तकारस्य चकारे परे एव तकारस्य चकारादेशः, थकारस्य छकारे परे एव छकारादेशः, दकारस्य जकारे परे एव जकारादेशः, धकारस्य झकारे परे एव झकारादेशः, नकारस्य ञकारे परे एव ञकारादेशः इत्येवं रीत्या अर्थः स्यात्। परन्तु उद्देश्य निमित्तयोः यथासंख्यं नास्ति इति। कथं न्यायते अत्र उद्देश्य निमित्तयोः यथासंख्यं नास्ति इति? तत्र प्रमाणं च वर्तते, शात् इति सूत्रम्। इदं सूत्रं श्चुत्व निषेधकं सूत्रं। नपदान्ताट्टोरणाम् इत्यस्मात् सूत्रात् न इति पदम् अनुवर्तते। स्तोश्चुनाश्चुः इत्यस्मात् सूत्रात् स्तोहोश्चुः इति च अनुवर्तते। च शकारात् परत्र विद्यमानयोः सकार तवर्गयोः शकार चवर्गौ न इत्यर्थः सिद्ध्यति। तर्हि विष्णः प्रश्नः, शकारात् परत्र नकारः वर्तते, अतः तत्र श्चुत्व निषेधात् प्रश्न्यः विष्ण्यः इत्यनिष्टरूपं वार्यते। यदि उद्देश्य निमित्तयोरपि यथासंख्यं स्यात् तर्हि नकारस्य ञकारेण योगे सत्येव ञकारस्य प्राप्तिः, शकारेण योगे सति नकारस्य ञकारादेशस्य प्राप्तिरेव न। तर्हि शात् इति इदं सूत्रं व्यर्थं सत् सूत्रारम्भस्य निष्प्रयोजनत्वात् इदमेव सूत्रम् उद्देश्य निमित्तयोः यथासंख्यं नास्ति इति ज्ञापयति। अतः शकारात् परत्र नकारे सत्यपि तस्य नकारस्य ञकारादेशस्य प्राप्तिर्वर्तते, तद्वारणार्थं सूत्रमिदं सार्थकं दृश्यते। अतः शात् इति इदं सूत्रं स्तोश्चुनाश्चुः इत्यस्मिन् सूत्रे उद्देश्य निमित्तयोः यथासंख्याभावं ज्ञापयति इति। एवं च स्तोश्चुनाश्चुः इति इदं सूत्रं व्याख्यातं। ततः परम् अग्रे शुनाष्टुः इति इदं सूत्रम् अधिकृत्य पश्यामः। अस्मिन् सूत्रे ज्ञातव्याः मुख्याः अंशाः: सूत्रार्थः, अनुवृत्तिः, उदाहरणं। ततः परम् अत्रापि सूत्रे तोषीति सूत्रेण उद्देश्य निमित्तयोः यथासंख्याभावः बोध्यते, सः विषयश्च। ष्टुनाष्टुः इति सूत्रं द्विपदात्मकम् इदं सूत्रं ष्टुनाष्टुः। स्तोश्चुनाश्चुः इत्यस्मात् सूत्रात् स्तोः इति पदम् अनुवर्तते। तथा च स्तोः ष्टुना योगे ष्टुः स्यात् इत्यर्थः सिद्धः। यथा वा स्तोश्चुनाश्चुः इत्यस्मिन् सूत्रे तत्र इतरेतर योगद्वन्द्वाश्रयणे एकवचननिर्देशः साधुः इति, अथवा समाहारद्वन्द्वाश्रयणे पुंस्त्वनिर्देशः साधुः इति यः विषयः उक्तः सः विषयः अत्रापि बोध्यः। स्तोः ष्टुना ष्टुः इति वर्तते। अत्रापि ष्टुना ष्टुः इत्यत्रापि तथैव द्वन्द्वसमासः कृतः। यदि इतरेतर योगद्वन्द्वश्चेत् द्विवचनेन भाव्यं, ष्टुभ्याम् इति भाव्यं। ष्टुना इति एकवचनं वर्तते, तत् एकवचननिर्देशः साधुः सौत्रत्वात् इति वक्तव्यम्। समाहारद्वन्द्वाश्रयणे नपुंसकलिङ्गेन भाव्यं, परन्तु पुंस्त्वे वर्तते इति पुंस्त्वनिर्देशः साधुः इति वक्तव्यः। एवं च सूत्रार्थः अयं भवति अस्य सकारटवर्गयोः शकारटवर्गौ स्तः शकारटवर्गाभ्यां योगे इत्यर्थः सिद्धः।
उदाहरणेन पश्यामः। तत् टीका, अत्र तकारात् परत्र टवर्गीयवर्ण टकारः अस्ति, अतः तत्र तकारस्य टकारादेशे तत् टीका इति रूपम्। पेष्टा, तत्र सकारस्य टवर्गेन योगात् सकारस्य शकारादेशे पेष्टा इति रूपम्। चक्रिन् ढौकसे, हे चक्रिन् ढौकसे, नकारः वर्तते, नकारात् परत्र ढकारः वर्तते इति कारणात् नकारस्य स्थाने, दन्त्यस्य नकारस्य स्थाने मूर्धन्या ढकारादेशो भवति। चक्रन् ढौकसे इति रूपं सिद्धम्। एवं च सकारस्य स्थाने शकारादेशः, तवर्गस्य स्थाने टवर्गादेशः। अत्रापि उद्देश्यनिमित्तयोः यथासंख्यं वर्तते। च सकारस्य शकारादेशः, तवर्गस्य टवर्गः। तत्र तकारस्य टकारः, थकारस्य ठकारः, दकारस्य डकारः, धकारस्य ढकारः, नकारस्य अणकारः इत्येवं सूत्रार्थः बोध्यः। पेष्टा, तट्टीका, चक्रिन् ढौकसे इत्यादीनि उदाहरणानि। अत्र च सूत्रे उद्देश्यनिमित्तयो यथासंख्यं नास्ति इति ज्ञाप्यते तोष्यि इति सूत्रेण। तवर्गस्य ष्टुत्वं निषिध्यते शकारे परे। यदि उद्देश्यनिमित्तयोरपि यथासंख्यं स्यात् तर्हि तवर्गस्य टवर्गे परे एव ष्टुत्वप्राप्त्या शकारे परे ष्टुत्वस्य प्राप्तिरेव नास्ति। परन्तु सूत्रमिदं शकारे परे तवर्गस्य ष्टुत्वं निषेधति। अतः अत्र इदं सूत्रमेव प्रमाणं भवति। अत्र उद्देश्यनिमित्तयो यथासंख्यं नास्ति इत्यत्र। सन् षष्ठः, अत्र तवर्गात् परत्र शकारः अस्ति, अतः तस्य नकारस्य मूर्धन्यादेशो नास्ति ष्टुत्वेन, अतः सन् षष्ठः इत्येव रूपम्। एतदग्रे उदस्तास्तम्भोः पूर्वस्य इति सूत्रस्य व्याख्यानं पश्यामः। अत्र द्रष्टव्याः अंशाः सवर्णपदस्यानुवृत्तिः, परसवर्णशब्दात् केवलसवर्णशब्दः अनुवर्तते इति सूत्रार्थः। उदाहरणम् उत्थानम् उत्तम्भनम् इत्युदाहरणम्। ततः परम् उदाहरणे बाह्यप्रयत्नस्य कथम् उपयोगः उदाहरणस्य विनियोगाय। उदाहरणे वर्णविनियोगाय, पूर्वसवर्णस्य विनियोगाय बाह्यप्रयत्नस्य कथम् उपयोगः इति च द्रष्टव्यः अंशः वर्तते। उदस्तास्तम्भोः पूर्वस्य इति सूत्रम्। उदः स्थास्तम्भोः पूर्वस्य इति पदच्छेदः। स्था च स्तम्भ च अनयोः द्वन्द्वः स्तास्तम्भौ, तयोः स्तास्तम्भोः। उदः इति पञ्चम्यन्तं पदं, स्तास्तम्भोः इति षष्ट्यन्तं पदम्। उदः परयोः स्तास्तम्भोः पूर्वस्य। तत्र अनुस्वारसै परसवर्णः इत्यस्मात् सूत्रात् सवर्णपदमात्रम् अनुवर्तते। एवं च उदः परयोः स्थास्तम्भो पूर्वस्य पूर्वत्र वर्तमानः यो वर्णः तस्य सवर्णः आदेशो भवति। कस्य स्थाने? पंचमी निर्देशने इदं कार्यं विहितम्। अतः तस्मादित्युत्तरस्य इति सूत्रस्य उपस्थित्या उदः परयोः स्थास्तम्भोः इत्यर्थः लब्धः। अतः तत्र परमुद्दिश्य कार्यं विहितमिति कारणात् आदेः परस्य इति सूत्रस्य च उपस्थितिर्भवति। अतः परस्य यद्विहितं कार्यं तत्तस्य आदेर्बोध्यम् इत्युक्तत्वात् उदः परयोः स्थास्तम्भोः आदेः सकारस्य इत्यर्थः। आदेः पूर्वसवर्णादेशो भवति इत्यर्थः लभ्यते। उदस्तास्तम्भोः पूर्वस्य इत्यस्मिन् सूत्रे अनुस्वारस्य परसवर्णः इति सूत्रात् सवर्णपदम् अनुवर्तते। परसवर्णः इति इदं पदं तत्र समस्तं पदं। तस्य शब्दस्य समस्तत्वेपि तदेकदेशः सवर्णशब्दमात्रम् अत्र अनुवर्तते। तोर्ली इत्यस्मिन् सूत्रे तु परसवर्णशब्दः सम्पूर्णम् अनुवर्तते। तवर्गस्य लकारे परे परसवर्णो भवति इति च तस्तोर्ली इत्यस्मिन् सूत्रे परसवर्ण इति सम्पूर्णं पदम् अनुवर्तते। अत्र उदस्तास्तम्भोः पूर्वस्य इत्यत्र समस्तेऽपि पदे केवलं सवर्णपदम् अनुवर्तते इति इदम् अस्मिन् विषये किञ्चित् अत्र वक्तुकामः अस्मि। अत्र परसवर्णशब्दे पकारोत्तरवर्त्यकारोऽपि स्वरितः, सवर्णशब्दे सकारोत्तरवर्त्यकारोऽपि स्वरितः। अत्र सकारोत्तरवर्त्यकारस्य स्वरितत्व प्रतिज्ञानात् केवलं सवर्ण इति पदम् अत्र अनुवर्तते समस्तादपि पदात् तदेकदेशः। अन्यथा परसवर्ण इत्यत्र
पकारोत्तरवर्त्यकारस्य स्वरितत् स्वर विज्ञानेनैव संपूर्णस्य शब्दस्य अनुवृत्तिः स्यात् तच्च तोर्ली इत्यत्र अपेक्षितम् इति कारणात् पकारोत्तरवर्त्यकार स्वरितत्वेन प्रतिज्ञातः तेन परसवर्ण शब्द संपूर्णम् अनुवर्तते। एतावता एव अस्य चारितार्थे सिद्धेपि पुनः सकारोत्तरवर्त्यकारोपि स्वरितत्वेन प्रतिज्ञातः इति कारणात् पुनः तत्र सवर्णपदमात्रम् अनुवर्तते उदस्ताः स्तम्भोः पूर्वस्य इत्यस्मिन् सूत्रे। यदि अस्य समस्त पदत्वात् इदं सूत्रं संपूर्णमेव इदं पदं संपूर्णमेव अनुवर्तेत इत्यभिप्रायः स्यात् तर्हि स्थलद्वये स्वरितस्वर प्रतिज्ञानस्य फलम् उभयतः पकारोत्तरवर्त्यकारस्य च सकारोत्तरवर्त्यकारस्य च स्वरितत्व प्रतिज्ञानं निष्फलं स्यात्। अतः उदस्तास्तम्भोः पूर्वस्य इत्यत्र पूर्वस्य किम् इति सम्बन्ध्याकाङ्क्षायां तत्र केवलं सवर्ण इति पदमात्रं सम्बध्यते सकारोत्तरवर्त्यकारस्य स्वरितत्वस्वरात्। अतः केवलं सवर्ण शब्दस्य अत्र सम्बन्धः। एवं च उदः परयोः स्तास्तम्भो पूर्वसवर्णः दकारसवर्ण आदेशो भवति। तर्हि उत् स्थानम् इति वर्तते, उत् इत्युपसर्गः स्थानम् इति वर्तते। अत्र उद् स्थानम् इति स्थिते दकारसवर्ण आदेशः सकारस्य स्थाने कर्तव्यः। तर्हि दकारस्य सवर्णाः पञ्च त थ द ध न एतेषु कः कर्तव्यः तस्य सकारस्य स्थाने इति चेत् इदानीं बाह्यप्रयत्नस्य उपयोगं कृत्वा सकारस्य स्थाने कः आदेशः कर्तव्यः इति उच्यते। बाह्यप्रयत्नाः 11 बाह्यप्रयत्नाः सन्ति। तत्र उदात्त अनुदात्त स्वरित रूपबाह्यप्रयत्नाः अज्वर्णानाम्, अन्ये 8 बाह्यप्रयत्नाः ये वर्तन्ते ते हल् वर्णानां विवारः श्वासः अघोषः संवारः नादः घोषः अल्पप्राणः महाप्राणः इति 8 बाह्यप्रयत्नाः हल् वर्णानाम्, उदात्त अनुदात्त स्वरित बाह्यप्रयत्नाः अज्वर्णानाम्। आहत्य 11 बाह्यप्रयत्नाः उदात्त अनुदात्त स्वरित बाह्यप्रयत्नाः अज्वर्णानाम्, अन्ये अवशिष्टाः 8 वर्णाः हल् वर्णानाम् इति भेदः वर्तते। तत्र एकैकस्यापि हल् वर्णस्य 4 बाह्यप्रयत्नाः भवन्ति। तत्र क च ट त प इत्येतेषां वर्णानां विवार श्वास घोष अल्पप्राणः बाह्यप्रयत्नो भवति। ख छ ठ थ फ इत्येतेषां वर्णानां विवार श्वास घोष महाप्राणः बाह्यप्रयत्नो भवति। गजड दब इत्येतेषां वर्णानां संवारनाद घोष अल्पप्राणः बाह्यप्रयत्नो भवति। घ झ ढ ध भ इत्येतेषां वर्णानां संवारनाद घोष महाप्राणः बाह्यप्रयत्नो भवति। ततः परं ङ ञ ण न म इत्येतेषां वर्णानां संवारनाद घोष अल्पप्राणः बाह्यप्रयत्नो भवति। एवं च श श स इत्येतेषां त्रयाणां वर्णानां विवारः श्वासः अघोषः महाप्राणश्च बाह्यप्रयत्नो भवति। यावार ल इत्येतेषां वर्णानां संवारनाद घोष अल्पप्राणः बाह्यप्रयत्नो भवति। हकारस्य संवारनाद घोषः महाप्राणश्च बाह्यप्रयत्नो भवति इति एवं एकैकस्यापि हल् वर्णस्य 4 बाह्यप्रयत्नाः सिद्ध्यन्ति। तत्र उद् स्थानमित्यवस्थायां दकार सवर्णाः 5। तर्हि कः सकारस्य स्थाने कर्तव्यः? सकारस्य बाह्यप्रयत्नस्तु विवारः श्वासः अघोषः महाप्राणश्च। त द न एतेषां त्रयाणां वर्णानाम् अल्पप्राणः बाह्यप्रयत्नः इति कारणात् महाप्राणस्य सकारस्य स्थाने एते आदेशाः भवितुं नार्हन्ति। अतः एते 3 वर्णाः निवृत्ताः। अवशिष्टौ 2 थ ध च। धकारस्य महाप्राणप्रयत्नत्वेपि संवारनाद घोष बाह्यप्रयत्नवत्वात् धकारोपि निवर्तते। अवशिष्टः थकारः। सकार थकारयोः बाह्यप्रयत्नसाम्यम् अस्ति। सकारोपि विवार श्वास घोष महाप्राणवान्, थकारोपि विवार श्वास घोष महाप्राणप्रयत्नवान्। अतः सकारस्य स्थाने थकारादेशो भवति। उद् थ थानम् इति जायते। ततः परं चर्त्वेन दकारस्य तकारादेशे उत् थ थानम् इति जाते। तत्र थकारस्य तत्र झरोझरि सवर्णे इति सूत्रेण थकारस्य लोपो भवति। उत्थानम् इति रूपं जायते।
हलः परस्य झरः लोपो वा स्यात् सवर्णे झरि इति थकारस्य विकल्पेन लोपः उत्थानम् इति रूपं जायते। लोपाभाव पक्षे थकारद्वय श्रवणं भवति। तत्र उत थ थानम् इत्यवस्थायां सकारस्य थकारादेशे कृते तस्य सकारस्थानिकस्य थकारस्य चर्त्वेन तकारादेशो नास्ति। उदस्तास्तंभोः पूर्वस्य इति सूत्रेण पूर्वसवर्णस्य असिद्धत्वात्। अतः झरोझरि सवर्णे इति सूत्रेण थकारस्य साक्षात् लोपः उत्थानम् इति रूपं सिद्ध्यति। एवञ्च बाह्यप्रयत्नस्य विवारश्वासघोष महाप्राणबाह्यप्रयत्नवतः सकारस्य स्थाने विवारश्वासघोष महाप्राणप्रयत्नवान् थकारादेशः प्रवर्तते। केचन चयोद्वितीयाशरि पौस्करसादेरिति वाच्यमित्यनेन तकारस्य थकारादेशो भवति इत्युक्तं, तदपि सर्वात्मना अयुक्तम्। एवञ्च अत्र उदस्तास्तंभोः पूर्वस्य इत्यस्मिन् सूत्रे सवर्णशब्दस्य एकदेशस्य अनुवृत्तिः तदुदाहरणं च बाह्यप्रयत्नस्य उपयोगं च दृष्टवन्तः। इत ऊर्ध्वं खरिच इति सूत्रमधिकृत्य पश्यामः। खरिच झलां जशोन्त इत्यस्मात् सूत्रात् झलाम् इति पदम् अनुवर्तते। अभ्यासे चर्च इत्यस्मात् सूत्रात् चर् इत्यनुवर्तते। खरिपरे झलां चरस्युः इति सूत्रार्थः लब्धः। सूत्रमिदं कस्मिन् सन्दर्भे आगतम् इति चेत् तद् शिवः इति स्थितिः। अत्र दकारस्य स्तोश्चुनाश्चुः इति सूत्रेण जकारादेशे कृते दकारात् परत्र शकारः वर्तते। स्तोश्चुनाश्चुः इति सूत्रेण दकारस्य जकारे तज् शिवः इति रूपम्। तज् शिवः इति जाते अत्र खरिच इति सूत्रेण जकारस्य चकारादेशः प्रवर्तते। चकारादेशोत्तरं तत् षष्चोटि पदान्ता जयपुरस्य सस्य छो वा स्यादटि इत्यर्थकेन षष्चोटि इति सूत्रेण शकारस्य छकारादेशे तच्छिवः इति रूपं सिद्ध्यति। तर्हि तज् शिवः इत्यवस्थायां जकारस्य स्थाने चकारादेशः तच् शिवः इति रूपं जायते। तत्र जकारः झल् परत्र खर् छकारः वर्तते। अतः तस्मिन् परे झलः जकारस्य चर् आदेशः। अतः अत्रापि स्थानसाम्यमादाय जकारः तालव्यः। अतः जकारस्य तालव्यस्य स्थाने तालव्यः चकारः भवति। तच् शिवः इति रूपं जायते। अत्र प्राचीनानाम् उक्तिम् अत्र अनुद्य तस्य मतं खण्डयति अत्र ग्रन्थकारः मनोरमाकृत्। प्राचीनैः किमुक्तम् इति चेत् तत्र तत् शिवः इति स्थितिः। तत्र तकारस्य जस्त्वेन दकारादेशो भवति। दकारादेशे कृते पुनः तत्र चर्त्वेन तकारादेशः इत्युक्तम्। तत् सुतराम् अयुक्तम् इति अत्र ग्रन्थकारः खण्डयति। तत्र च प्राचीनानाम् अस्य वचनस्य च समर्थनाय कैश्चित् प्रयासः कृतः, तदपि अयुक्तमेव इति तेषां वचनं च अत्र खण्ड्यते। यतः अस्य साधुत्वं नास्ति। अयं शब्दः वस्तुतः दकारान्तः तद् इति। अतः तत् शिवः इति स्थितिः आदौ एव न भवति। अतः तेषां प्राचीनानां कथनं किं तत् शिवः इति स्थितिः। तत्र तकारस्य जस्त्वं ततः परं पुनः खरिच इति सूत्रेण चर्त्वं तत् शिवः इति रूपं जायते इति इदम् उदाहरणं दत्तं तैः। तद् सुतराम् अयुक्तं। यतोहि शब्दोऽयं दकारान्तः शब्दः तद् इति सर्वादिगणे दान्तत्वेन तस्य पाठात्। अतः तत् सुतराम् अयुक्तं। तत्र प्राचीनानां कथनस्य व्याख्यानं कैश्चित् कृतं। तद् इत्यवस्थायां चर्त्वेन तकार क्रियते, ततः परं जस्त्वं क्रियते। तत्र तद् इत्यवस्थायां वावसाने इति सूत्रेण चर्त्वं कृत्वा ततः परं जलां जशोन्ते इति सूत्रेण जस्त्वं कृत्वा ततः परं जलां जशोन्ते इति सूत्रेण जस्त्वेन सम्पन्नस्य दकारस्य खरिच इति सूत्रेण चर्त्वेन तकारः सम्पाद्यते इत्येवं तस्य व्याख्यानं कृतवन्तः। तत् सुतराम् अयुक्तं। यतः तत्र प्रक्रिया का प्रदर्शिता तैः तत् इत्यवस्था तद् इति स्थितिः। तत्र वावसाने इत्यनेन सूत्रेण चर्त्वम् आदौ प्रदर्श्य तत् इति रूपं सम्पादितं। ततः परं जलां जशोन्ते इति सूत्रेण जस्त्वम् इति प्रतिपादितं। ततः परं खरिच इति सूत्रेण चर्त्वेन तकारादेश इति च प्रतिपादितः। तदयुक्तं भवति। यतोहि वावसाने इति इदं सूत्रं जस्त्वापवादकं सूत्रम्। अतः
आदौ जस्त्वं बाधित्वा वावसाने इति सूत्रेण चर्त्वं क्रियते। एवं च चर्त्वेन जस्त्वस्य बाधात् वावसाने इति चर्त्वकरणोत्तरं पुनः जस्त्वस्य प्रवृत्तिर्भवितुमेव नार्हति इति। यतोहि सत्यपि संभवे तस्य बाधनं भवत्येव। तदेव प्रतिपादयति तक्रकौण्डिन्यन्यायश्च। ब्राह्मणेभ्यो ददिदीयतां तक्रं कौण्डिन्याय इति वाक्यद्वयं वर्तते। कौण्डिन्य गोत्रोत्पन्नेभ्यः ब्राह्मणेभ्यश्च तक्रदानोत्तरं ददिदानं प्राप्तम् अथवा पूर्वत्र वा तक्रदानोत्तरं वा पूर्वत्र वा अवश्यं ददिदानं प्राप्तं वर्तते। ददिदानस्य पुनः संभवः वर्तते, परन्तु ददिदानस्य तक्रदानेन बाधो भवति। सत्यपि संभवे बाधः भवति। अतः वावसाने इति सूत्रेण चर्त्वे कृते पुनः जस्त्वस्य संभावना अस्ति चेदपि वावसाने इति सूत्रेण जस्त्वं बाधितं चेत् बाधितमेव, पुनः तस्य अवकाशो नास्ति इति तात्पर्यम्। अतः तेषां कथनं यदासीत् तद् इत्यवस्थायां वावसाने इत्यनेन चर्त्वे ततः परं जलां जशोन्ते इति सूत्रेण जस्त्वे ततः परं खरिच इति सूत्रेण चर्त्वं तत्सूत्राम् अयुक्तमेव तक्रकौण्डिन्यन्यायस्य विरोधात्। एतदेव भाष्ये च अयमेव विषयः प्रतिपादितः। अतः एतदुत्तरं डस्सी धुट् इति सूत्रस्य व्याख्यां पश्यामः। डस्सी धुट् अत्र सूत्रे द्रष्टव्याः ज्ञातव्याः मुख्याः अंशाः वर्तन्ते। सूत्रार्थः धुडागमस्य टित्वात् आद्यवयवत्वं तदुदाहरणं षट् सन्तः इति। तत्र उभयनिर्देशे पञ्चमी निर्देशो बलीयान् इति परिभाषा व्याख्या। धुटः परादित्वं किमर्थं तुडागमः कुतो न कृतः इत्येते विषयाः अत्र बोध्यन्ते। ढस्सी धुट् इति सूत्रं। डः सी धुट् इति त्रिपदात्मकमिदं सूत्रं। डः इति पञ्चम्यन्तं पदं, सी इति सप्तम्यन्तं पदं, धुट् इति प्रथमान्तं पदं। दुडागमः विधीयते अनेन सूत्रेण। धुट् इत्यत्र टकारस्य हलन्त्यमिति सूत्रेण इत्संज्ञा, उकारस्य अनुनासिकत्वात् उपदेशे अनुनासिके सूत्रेण इत्संज्ञा, उभयोरपि तस्य लोपः इति सूत्रेण लोपः, धकारमात्रम् अवशिष्यते। अयम् आगमः भवति। अतः आगमानां मित्रवत् स्वभावः इति कारणात् उद्देश्यस्य सामीप्ये भवति। टित्वात् उद्देश्यस्य पूर्वत्र भवति आद्यन्तौ टहितौ इति सूत्रानुसारं। परन्तु तत्र उद्देश्यं किम् इति निर्णयः कार्यः। डः इति पञ्चम्यन्तं, सी इति सप्तम्यन्तं। डः इति पञ्चम्यन्तम् इति कारणात् तस्मादित्युत्तरस्य इति सूत्रं च प्रवर्तते। सी इति सप्तम्यन्तम् इति कारणात् तस्मिन् इति निर्दिष्टे पूर्वस्य इति सूत्रं च अत्र प्रवर्तते। तथा च उभयोः सूत्रयोः प्रवृत्तौ डकारात् परस्य सकारस्य दुडागमः कर्तव्यः इत्यर्थो वा सकारे परे डकारस्य दुडागमः कर्तव्यो वा इति संशयः जायते। तर्हि कः अर्थः अत्र वक्तव्यः इति संशयः जायते। तर्हि तदानीम् उपस्थिता वर्तते काचित् परिभाषा। उभयनिर्देशे पञ्चमी निर्देशो बलीयान् इति। यत्र पञ्चम्यन्तं पदं च निर्दिष्टं, सप्तम्यञ्चं च पदं निर्दिष्टं, तत्र पञ्चमी निर्दिष्टं पदमेव बलवत् इति। पञ्चम्यन्तनिर्देशस्य शब्दस्यैव बलवत्वं तया परिभाषया बोध्यते। किमर्थं? तस्मिन्निति निर्दिष्टे पूर्वस्य इति सूत्रात् परत्र तस्मादित्युत्तरस्य इति सूत्रं वर्तते। परत्वात् इति हेतुः दत्तः। उभयनिर्देशे पञ्चमी निर्देशो बलीयान् परत्वात्। अनयोः सूत्रयोः परं सूत्रं तस्मादित्युत्तरस्य इति सूत्रम्। अतः पञ्चमी निर्देशस्य बलवत्वं बोधितम्। अतः डः इति पञ्चम्यन्तश्रवणात् तस्मादित्युत्तरस्य सूत्रस्य उपस्थितिः, न तु तस्मिन्निति निर्दिष्टे पूर्वस्य इति सूत्रस्य। अतः डकारात् परस्य दुडागम सकारस्य दुडागमः स्यादित्येव अर्थः वक्तव्यः। उदाहरणं किं? षड् सन्तः। षड् इति तावत् शश् शब्दस्य प्रथमा बहुवचने रूपं। शश् शब्दात् झस् प्रत्यये कृते शस् जस् शस् अनुबन्धलोपे शस् अस् इति भवति। तत्र षट्संज्ञा वर्तते श्नान्ता षट् इति सूत्रेण। ततः परं षट्संज्ञायां प्राप्तायां षड्भ्यो लुक् इति सूत्रेण जसः लुक् शस् इति जाते पदान्ते शकारः वर्तते। अतः तस्य जलां जशोन्ते इति सूत्रेण शकारस्य डकारादेशः। षड् सन्तः। वावसाने इति विकल्पेन चर्त्वे षट् सन्तः इति रूपं सिद्ध्यति। रूपद्वयं षड् सन्तः षट् सन्तः। तत्र डकारात् परत्र सकारः वर्तते, अतः सकारस्य धुडागमः। षड् ध सन्तः। धकारस्य सकारं खरं निमित्तीकृत्य धकारस्य जल् वर्णस्य खरिच इति सूत्रेण चर्त्वे षड् त् सन्तः इति रूपं। पुनः तकारं खरं निमित्तीकृत्य डकारस्य झल् वर्णस्य खरिच इति सूत्रेण चर्त्वे षट् त् सन्तः इति रूपं सिद्ध्यति। एवं च
धकारस्यापि खरिच इति सूत्रेण चर्त्वेन तकारः, डकारस्य च खरिच इति सूत्रेण चर्त्वेन टकारः च षट् सन्तः इति रूपं सिद्ध्यति। अत्र प्रश्नः कृतः चयो द्वितीयाशरि पौष्करसार्धेरिति वाच्यमिति सूत्रेण धकारस्य चर्त्वोत्तरं तकारे तकारादेशे सिद्धे तस्य तकारस्य द्वितीयाः वर्णाः भवन्तु शर् यदा परत्र भवति पौष्करसादीनां मते इति। तत् तकारस्य थकारादेशः आशङ्कितः परन्तु तन्न भवति चर्त्वस्य सिद्धत्वात्। तद्वार्तिकदृष्ट्या खरिच इति सूत्रम् असिद्धं भवति। अतः तत्र धकार एव दृश्यते, चै वर्णः न दृश्यते अपितु धकारः दृश्यते इति कारणात् तस्य द्वितीयाक्षराणाम् आदेशत्वेन प्रवृत्तिर्नास्ति। तत्रापि षट् सन्तः इत्येव रूपम्। ततः परम् अत्र दुडागमः विहितः अत्र सकारमुद्दिश्य, ततः परं तस्य चर्त्वेन तकारादेशः क्रियते। किमर्थं तथा? साक्षात् तुडागम एव विधीयताम्, डस्सि डस्सि तुट् इत्युच्यताम्, तर्हि प्रक्रियालागमं भवति। दुडागमं कृत्वा ततः परं खरिच इति सूत्रेण चर्त्वं कर्तव्यं। साक्षात् तुडागमस्य विधाने प्रक्रियालागमम् अस्ति इति चेत् न, तदयुक्तं भवति तथा विधाने। तो यदा तुडागमेव क्रियते चर्त्वाभावात् डस्ति धुट् तुडागमस्य असिद्धत्वाभावात् अतः तकारस्य द्वितीयाक्षराणाम् आदेशत्वं स्यादित्यनिष्टापत्तिः। अतः तुडागम विधानम् अयुक्तम्। इदानीं डकार सकारयोर्मध्ये धकारः पतितः, ततः परं तत्र चर्त्वेन धकारस्य तकारादेशः कृतः। किमर्थं दुडागमः विहितः? डकारमुद्दिश्य उद्दिश्य धुक्कागम विधीयताम्। डकारमुद्दिश्य धुक्कागम विधाने धुगागमस्य कित्वात् डकारात् परत्र भवति, अर्थात् सकारात् पूर्वत्र भवति। डकार सकारयोर्मध्ये पतितो भवति अयं धुक्कागमः। अतः ततः परं चर्त्वे कृते षट् सन्तः इति रूपं सिद्ध्यति। किमर्थं? दुडागमः विहितः, कुतो धुकागमः कुतो न विहितः? अर्थात् तात्पर्यमिदं दुडागमं विधाय सकारस्य आद्यवयवत्वेन किमर्थं बोधितः? डकारमुद्दिश्य धुकागमं विधाय तस्य अन्तावयवत्वबोधनेपि रूपे वैलक्षण्यं नास्ति खलु इति प्रश्नस्य आशयः। तदानीमपि षट् सन्तः इति रूपस्य सिद्ध्या किमर्थं दुडागमः विहितः, किमर्थं धुक् न इति प्रश्नः कृतः। तस्य समाधानमुच्यते, यदि धुकागमः कृतः स्यात् तर्हि सकारस्य स्तोश्चुनाश्चु इति सूत्रेण सकारस्य शकारादेशः स्यात्। षड्त् सन्तः इति जाते तकारात् परत्र सकारः वर्तते इति कारणात् स्तोश्चुनाश्चु इति सूत्रेण तत्र सकारस्य शकारादेशः स्यात् इत्यनिष्टं स्यात्। षट्त् शन्तः इत्यनिष्टं स्यात्। दुडागमे कृते तु नायं दोषः। षड् षड्त् सन्तः इत्यवस्थायां तत्र पदान्ताटवर्गात् परत्र सकार तवर्गस्य सत्त्वात् तत्र ष्टुत्वं नास्ति इति षट्त् सन्तः इति रूपं सिद्ध्यति। अन्यथा षट्त् सन्तः इत्यत्र टकारस्य ष्टुत्वेन षट्ट् सन्तः इत्यनिष्टं स्यात्। अतः दुडागमः एव विहितः, न तु दुगागमः। षट्त् सन्तः इति जाते अत्र टकार नकार विसर्गाणां द्वित्वविकल्पे सति षोडश रूपाणि भवन्ति। ततः परं कयः शरः इति सकारद्वित्वे 32 रूपाणि भवन्ति इति अत्र विशेषः कश्चन वर्तते।